शम्भुनातुः। ॐ अच्युताय नमः। ॐ केशवाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमो नमः। हस्तो प्रचालयेतः। हरिः ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायतः। स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो दधातु। ॐ श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ काशी विश्वनाथाय नमः। ॐ गंगा भागीरथी देव्यै नमः। ॐ वृद्धिबुद्धिसंहिताय श्रीमन्महागणाधिपतये नमः। ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा धर्मकार्येषु सर्वदा मङ्गलकार्येषु सर्वदा। ॐ भूर्भुवस्वः स्वस्ति मङ्गलप्रार्थनायां समर्पयामि नमस्करोमि। अथ आरती पूजन संकल्पः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ विष्णुर्विष्णुर्विष्णुर् श्रीमद्भगवतो प्राण विष्णुरागया प्रवर्तमानस्य अद्यासि ब्राह्मणो अहनि द्वितीया प्रार्थे श्रीश्वेतवरः कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गतके वर्तमान समये उत्तराखण्ड प्रदेशे केदारखण्डान्तर्गतके दक्षमायापुरी हरिद्वार भूपत्वालायां श्री चैतन्य ज्योति अक्षय घाटे गंगायां सनिकटः प्रभुवादि षष्ठी संवत्सरणा मध्ये च सिद्धार्थ नामके संवत्सरे श्री सूर्ये उत्तरायणे श्री शरदितो मासानां मासोत्तमे पुण्या पवित्र मासहे चन्द्रार्के।